ॐ सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। खानिलाग्न्यब्धरित्र्यन्तं स्रक्फणीवोद्गतं यतः ध्वान्तच्छिदे नमस्तस्मै हरये बुद्धिसाक्षिणे अलब्ध्वातिशयं यस्माद्व्यावृत्तास्तमबादयः गरीयसे नमस्तस्मा अविद्याग्रन्थिभेदिने। नैष्कर्म्यसिद्धेः प्रथमस्य अध्यायस्य चतुश्चत्वारिंशत्तमः श्लोकः। का त्वसौ श्रुतिरिति चेत् यदा सर्वे प्रमुच्यन्त इति नु इति च वाजिनः कामबन्धनमेवेदं व्यासोऽप्याह पदे पदे। पूर्वं श्रुतिश्चेमं जगादार्थम् इत्यवादीत्। तत्र श्रुतिः किं जगाद, कम् अर्थं जगाद इति चेत् काममूला संसृतिः इतीमम् अर्थं श्रुतिर्जगाद। कामः संसारस्य कारणं भवति इत्ययम् अर्थः श्रुत्या उक्ता अभूत्, श्रुत्या उक्ता वर्तते इति अवोचत्। इदानीं का सा श्रुतिः इति चेत् आचार्यः श्रुतिं प्रदर्शयति। वस्तुतः श्रुतिद्वयं वर्तते। यदा सर्वे प्रमुच्यन्ते कामायेस्य हृदि श्रिताः अथ मर्त्यो मृतो भवति अत्र ब्रह्म समश्नुते इति। इदं वाक्यं कठोपनिषदि वर्तते, बृहदारण्यकोपनिषदि च वर्तते। यदा कामाः प्रमुच्यन्ते तदा मनुष्यः मर्त्यः अमृतत्वं प्राप्नोति, मोक्षं प्राप्नोति। इत्यनेन किं ज्ञायते इति चेत् यदा कामः अस्ति तदा संसारो वर्तते। कामसत्त्वे संसारसत्त्वं, तस्मात् कामः एव संसारस्य कारणम् इत्ययमर्थः अनेन वाक्येन उक्तो भवति। अपि च इति नु कामयमानः इति च वाजिनः। वाजिनः इत्युक्ते वाजसनेयिनः। इदं वाक्यम् आमनन्ति इत्युक्ते वाजिनः इत्युक्ते बृहदारण्यकोपनिषदि वर्तते इत्यर्थः। वाजिनः इत्युक्ते वाजसनेयिनः, वाजिशाखिनः एवम् आहुः, एवं पठन्ति, आमनन्ति। इति नु कामयमानः इति ये कामयमानाः सन्ति, कामिनः सन्ति, तेषां संसृतिः तत्र उक्ता वर्तते। वस्तुतः इमे द्वे अपि वाक्ये बृहदारण्यके वर्तते। यद्यपि प्रथमं वाक्यं कठोपनिषद्यस्ति,
तथापि बृहदारण्यकोपनिषदि अपि वर्तते इति कृत्वा इति नु वाजिनः इत्येवोक्तं वर्तते। द्वे अपि वाक्ये बृहदारण्यकोपनिषदि वर्तेते। इदानीं स्मृतिवाक्यं तत्र प्रदर्श्यते। कामबन्धनमेवेदं व्यासोऽप्याह पदे पदे। पदे पदे इत्युक्ते भूयो भूयः स्वीयेषु काव्येषु इतिहासे पुराणे च व्यासः अपि कामबन्धनमेवेदम् इति आह। इदं सर्वं कामबन्धनम् एव इत्युक्ते कामः एव संसारस्य कारणम् इत्यभिप्रायः। एवं स्मृतिः अपि तत्र प्रमाणं भवति। कामस्य संसारहेतुत्वे स्मृतिरपि प्रमाणं भवति। व्याख्यानं पश्यामः। यदा सर्वे प्रमुच्यन्ते कामा येस्य हृदि श्रिताः अथ मर्त्यो मृतो भवति अत्र ब्रह्म समश्नुते इति कठोपनिषदि बृहदारण्यके च। इति नु कामयमानः अथा कामयमानो यो कामो निष्काम आप्तकाम आत्मकामो न तस्य प्राणा उत्क्रामन्ति इत्यादि वाजिशाखिनः आहुः इत्यन्वयः। इदं वाक्यम् इति नु कामयमानः इति ये कामिनः सन्ति तेषां संसारित्वमुक्त्वा अथ अकामः यः अकामः निष्कामः आप्तकामः आत्मकामः इत्युक्ते यस्य कामाः न सन्ति तस्य मोक्षः प्रदर्शितः। न तस्य प्राणा उत्क्रामन्ति इत्यादि तस्य मोक्षो भवति इत्येतत् वाजिशाखिनः आहुः। इत्युक्ते वाजसनेयी शाखाध्यायिनः एवम् आमनन्ति पठन्ति इत्यन्वयः। कामबन्धनमेवेदं नान्यदस्तीह बन्धनम् इत्यादिना व्यासेन अपि कामस्य संसारकारणत्वं स्मर्यते इत्यर्थः। कामबन्धनमेव इदं जगत् कामबन्धनम् एव इत्युक्ते कामेन बध्यते अस्मिन् इति कामबन्धनम्। अस्मिन् जगति जीवाः बध्यन्ते। कथं बध्यन्ते इति चेत् कामेन बध्यन्ते। कामेन संसारम् अनुभवन्ति। नान्यदस्तीह बन्धनम् इह अन्यद्बन्धनं किमपि नास्ति। बन्धस्य अन्यत् किमपि हेतुः कोऽपि नास्ति इत्यादिना व्यासेन अपि कामस्य संसारकारणत्वं स्मर्यते। तस्मात् कामः संसारकारणं भवति इत्येतन्निश्चितम्। इदानीम् अग्रे पठामः। पञ्चचत्वारिंशत्तमस्य श्लोकस्य सम्बन्धः। एष संसारपन्था व्याख्यातः अथेदानीं तद्व्यावृत्तये कर्माणि आरादुपकारकत्वेन यथा मोक्षहेतुतां प्रतिपद्यन्ते तथा अभिधीयते। तस्यैवं दुःखतप्तस्य कथञ्चित् पुण्यशीलनात्
नित्येहाक्षालितधियः वैराग्यं जायते हृदि इति। एषः संसारपन्थाः व्याख्यातः। एतावता ग्रन्थसन्दर्भेण संसारपन्थाः इत्युक्ते संसारस्य कारणं किम् इत्येतत् उक्तं भवति। अथ इदानीं तद्व्यावृत्तये इत्युक्ते संसारात् निवृत्त्यर्थं, संसारव्यावृत्त्यर्थं, संसारनिवारणार्थं कर्माणि आरादुपकारकत्वेन यथा मोक्षहेतुतां प्रतिपद्यन्ते। संसारनिवृत्त्यर्थं किञ्चित् साधनम् अपेक्षितं। तत्र किं साधनम् इत्युक्ते साक्षात् साधनं तु ज्ञानमेव इत्येतत् पूर्वमेव अस्माभिर्विचारितं, निश्चितम्। इदानीं कर्माणि आरात् उपकारकत्वेन यथा मोक्षहेतुतां प्रतिपद्यन्ते, तत्र कर्माणि अपि साधनानि भवन्ति। मोक्षस्य साधनत्वेन कर्माणि यद्यपि साक्षात् साधनानि न भवन्ति, तथापि आरादुपकारकाणि भवन्ति। इत्युक्ते परम्परया उपकारकाणि भवन्ति। तत्र आरादुपकारकत्वम् इत्यत्र टिप्पणी वर्तते। आरादुपकारकत्वं च प्रधानस्वरूपानिर्वाहकत्वे सति फलजनकतांशे प्रधानस्य उपकारकत्वं, सन्निपत्योपकारकत्वं च प्रधानस्वरूपनिर्वाहकत्वम् इति सारार्थः। अत्र मीमांसादृष्ट्या तु एतत् सम्यक्, वेदान्तदृष्ट्या अत्र ईषत्क्लेशो वर्तते। आरादुपकारकत्वम् इत्युक्ते परम्परया उपकारकत्वम् इति अवगम्यते चेत् पर्याप्तं भवति। आरादुपकारकत्वेन यथा मोक्षहेतुतां प्रतिपद्यन्ते। वस्तुतः कर्माणि आरादुपकारकत्वेन मोक्षहेतवो भवन्ति इत्येतत् पूर्वमेव अभिहितम् इति मन्ये। प्रायः पूर्वमेतद् ग्रन्थेन विचारितम्। तथापि कर्माणि उपकारकतां प्राप्नुवन्ति इत्येतत् इदानीम् अभिधीयते। तस्यैवं दुःखतप्तस्य कथञ्चित् पुण्यशीलनात्, तस्य एवं दुःखतप्तस्य कस्यचित् संसारिणः कथञ्चित् पुण्यशीलनात्, कथञ्चित् अयं संसारी जीवः कदाचित् पुण्यं कर्म अनुतिष्ठति, किञ्चित् पुण्यं कर्म अनुतिष्ठति। तत् कथमित्युक्ते अयम् आदौ निष्कामं कर्म न अनुतिष्ठति। आदौ तु सर्वोपि प्रयोजनापेक्षया एव कर्माणि अनुतिष्ठति, इत्युक्ते काम्यमेव कर्म अनुतिष्ठति। किन्तु तत् काम्यम् अपि कर्म यदि अनुष्ठीयते, शास्त्रोक्तरीत्या अनुष्ठीयते चेत् तस्य मुख्यफलं यद्यपि काम्यं फलमेव भवति, स्वर्गादिकं भवति तस्य मुख्यं फलं, किन्तु तस्य अवान्तरं फलं चित्तशुद्धिरूपं भवति।
प्रायः किमुच्यते इति चेत् काम्यस्य कर्मणः फलं काम्यं फलमेव भवति, चित्तशुद्धिः काम्यस्य कर्मणः फलं न भवति इति प्रायः उच्यते। किन्तु वस्तुतः तथा नास्ति। काम्यमपि कर्म यद्यपि मुख्यतः प्राधान्येन काम्यमेव फलं जनयति, तथापि अवान्तरफलत्वेन चित्तशुद्धिं जनयति, किञ्चित् चित्तशुद्धिं जनयति, काम्यं कर्म एव। ततः परं यदा सः चित्तशुद्धिं प्राप्तवान् तदा सः काम्यं कर्म परित्यज्य निष्कामं कर्म अनुतिष्ठति। आदावेव सः निष्कामं कर्म न अनुतिष्ठेत्। कुतः इत्युक्ते निष्कामं कर्म अनुष्ठातुं निष्कामभावेन कर्मणः अनुष्ठानार्थं तस्य काचित् चित्तशुद्धिरपेक्षिता भवति, ईषच्चित्तशुद्धिरपेक्षिता भवति। यस्य चित्तं शुद्धमेव नास्ति सः निष्कामं कर्मापि नानुतिष्ठेत्। तस्मात् आदौ सः काम्यमेव कर्म अनुतिष्ठति। तस्मात् काम्यादेव कर्मणः तस्य ईषच्चित्तशुद्धिर्भवति। तदेवात्र उच्यते कथञ्चित् पुण्यशीलनादिति। इत्युक्ते काम्येन कर्मणा किञ्चित् चित्तशुद्धिप्रदं पुण्यं सः प्राप्नोति। ततः परं निष्कामं कर्म अनुतिष्ठति। निष्कामं कर्म एव अत्यनित्यं कर्म इति उच्यते। वस्तुतः नित्यं नैमित्तिकं प्रायश्चित्तम् एतत् सर्वं निष्कामं भवति। एतत् त्रयम् अपि निष्कामं कर्म इति वक्तुं शक्यते। अत्र उपलक्षणत्वेन नित्यं कर्म उक्तं वर्तते। नित्येह क्षालितधियः। नित्येह इत्युक्ते नित्यं कर्म, ईह इत्युक्ते चेष्टा कर्म, नित्येह इत्युक्ते नित्यं कर्म। तेन क्षालिताधीः यस्य सः नित्येह क्षालितधीः तस्य नित्येह क्षालितधियः। यस्य धीः इत्युक्ते बुद्धिः चित्तं नित्येन कर्मणा क्षालिता भवति इत्युक्ते शुद्धा भवति, सः नित्येह क्षालितधीः इत्युच्यते। आदौ सकामं कर्म अनुतिष्ठति, तेन ईषच्चित्तशुद्धिः प्राप्यते। ततः परं नित्यादिकं निष्कामं कर्म अनुतिष्ठति, तेन इतोपि अधिका चित्तशुद्धिः प्राप्यते। तदा किं भवति? हृदि वैराग्यं जायते। यदा चित्तं सम्यक् शुद्धं भवति, अत्यन्तं शुद्धं भवति, तदा एव हृदि वैराग्यं जायते। अन्यथा प्रायः वैराग्यं बहूनां न जायते। व्याख्यानम् एवं तावत् कामस्य संसारकारणत्वम् उक्तम्। एतावत्पर्यन्तं कामस्य संसारकारणत्वम् उक्तं। तस्य च तन्नाशो ज्ञानहानतः इति ज्ञानादज्ञाननिवृत्त्या निवृत्तिरप्युक्ता। यदि कामः संसारकारणं भवति तर्हि
ಸಂಸಾರನಿವೃತ್ತ್ಯರ್ಥಂ ಕಾಮಸ್ಯ ನಿವೃತ್ತಿರಪೇಕ್ಷಿತಾ ಭವತಿ. ಕಾಮಸ್ಯ ನಿವೃತ್ತಿಃ ಕಥಂ ಭವತಿ ಇತಿ ಚೇತ್ ಕಾಮಸ್ಯ ಯತ್ ಕಾರಣಂ ಭವತಿ ತಸ್ಯ ನಿವೃತ್ತಿಃ ಕಾಮಸ್ಯ ನಿವೃತ್ತ್ಯರ್ಥಂ ಅಪೇಕ್ಷಿತಾ ಭವತಿ. ಕಾಮಸ್ಯ ಕಾರಣಂ ಕಿಂ ಇತಿ ಚೇತ್ ಅಜ್ಞಾನಂ ತದೇವ ಉಕ್ತಂ ತನ್ನಾಶಃ ಅಜ್ಞಾನಹಾನತಃ ಇತಿ. ತನ್ನಾಶಃ ಇತ್ಯುಕ್ತೆ ಕಾಮಸ್ಯ ನಾಶಃ ಅಜ್ಞಾನಹಾನತೋ ಭವತಿ ಇತಿ ಜ್ಞಾನಾದ್ ಅಜ್ಞಾನನಿವೃತ್ತ್ಯಾ ನಿವೃತ್ತಿಃ ಉಕ್ತಾ. ಜ್ಞಾನಾದ್ ಯದಾ ಅಜ್ಞಾನನಿವೃತ್ತಿರ್ಭವತಿ ತದಾ ಕಾಮಸ್ಯಾಪಿ ನಿವೃತ್ತಿರ್ಭವತಿ ಇತ್ಯೇತತ್ ಪೂರ್ವಂ ಉಕ್ತಾ. ತತ್ರ ಸರ್ವಥಾ ಕರ್ಮಣಾ ಮುಕ್ತೌ ಅಪಿ ಅನುಪಯೋಗಶಂಕಾಯಾಂ. ಇದಾನೀಂ ಕಶ್ಚನ ಕಸ್ಯಚಿದೇವಂ ಶಂಕಾ ಸ್ಯಾತ್ ಯದಿ ಕರ್ಮಣಾ ಮೋಕ್ಷೋ ನ ಪ್ರಾಪ್ಯತೆ ಮೋಕ್ಷಃ ಜ್ಞಾನಸಾಧ್ಯ ಭವತಿ ಇತ್ಯೇತತ್ ಪೂರ್ವಂ ಯುಕ್ತಿತಃ ಉಕ್ತಂ ವರ್ತತೆ. ಏವಂ ಸತಿ ಕರ್ಮಣಾಂ ಸರ್ವಥಾ ಮುಕ್ತೌ ಅನುಪಯೋಗಶಂಕಾಯಾಂ. ಮುಕ್ತೌ ಮೋಕ್ಷಸಾಧನೆ ಕರ್ಮಣಾಂ ಕಿಮಪಿ ಪ್ರಯೋಜನಂ ನಾಸ್ತಿ ಇತಿ ಕಶ್ಚಿತ್ ಚಿಂತಯೇತ್. ಏವಂ ಸತಿ ಆಚಾರ್ಯಃ ಬ್ರೂತೆ ಕರ್ಮಣಾಂ ಸರ್ವಥಾ ಉಪಯೋಗೋ ನಾಸ್ತಿ ಇತಿ ನ. ಕರ್ಮಣಾಮಪ್ಯುಪಯೋಗೋ ವರ್ತತೆ. ಕಥಂ ಇತಿ ಚೇತ್ ಉಪಯೋಗಪ್ರಕಾರ ಪ್ರದರ್ಶನಾಯ. ಕರ್ಮಣಾಂ ಉಪಯೋಗಪ್ರಕಾರಃ ಕಃ, ಕಥಂ ಕರ್ಮಣಾಂ ಉಪಯೋಗಃ, ಕಿಂ ಕರ್ಮಣಾಂ ಪ್ರಯೋಜನಂ ಇತ್ಯೇತತ್ ಪ್ರದರ್ಶನಾಯ ಉತ್ತರಗ್ರಂಥಃ ಅಗ್ರಿಮಃ ಗ್ರಂಥಭಾಗಃ ಆರಭ್ಯತೆ. ಇತ್ಯಾಹ ಏಷ ಇತಿ ಏಷ ಸಂಸಾರಪಂಥಾ ವ್ಯಾಖ್ಯಾತಃ ಇತ್ಯಾದಿ. ಕಥಂಚಿದಿತಿ ಅತ್ರ ವ್ಯಾಖ್ಯಾನಂ ದ್ರಷ್ಟವ್ಯಂ. ಕಥಂಚಿದಿತಿ ಕಥಂಚಿತ್ ಪುಣ್ಯಶೀಲನಾದಿತ್ಯಸ್ತಿ ಮೂಲೆ. ಕಥಂಚಿತ್ ಇತ್ಯುಕ್ತೆ ಪುಣ್ಯಶೀಲನಸ್ಯ ದುರ್ಲಭತಾಂ ದರ್ಶಯತಿ. ತತ್ರ ಕಥಂಚಿತ್ ಇತ್ಯನೇನ ಪುಣ್ಯಶೀಲನಸ್ಯ ದುರ್ಲಭತ್ವಂ ಪ್ರದರ್ಶಿತಂ ಭವತಿ. ಪ್ರಾಯಃ ಜಂತವಃ ಪಾಪಾನಿ ಏವ ಅನುತಿಷ್ಠಂತಿ. ಪುಣ್ಯಶೀಲನಂ ಇತ್ಯುಕ್ತೆ ಪುಣ್ಯಕರ್ಮಾನುಷ್ಠಾನಂ ದುರ್ಲಭಂ ಏವ ಭವತಿ. ತಸ್ಮಾದೇವ ಕಥಂಚಿದಿತ್ಯುಕ್ತಂ. ಕಶ್ಚನ ಮನುಷ್ಯಾಣಾಂ ಸಹಸ್ರೇಷು ಕಶ್ಚನ ಪುಣ್ಯಂ ಕರ್ಮ ಅನುತಿಷ್ಠತಿ. ವ್ಯಾಖ್ಯಾನಂ ಕಾಮ್ಯೇ ಪುಣ್ಯೇ ಅಪಿ ಆನುಷಂಗಿಕೀ ಶುದ್ಧಿಃ ಅಸ್ತೀತಿ ತತಃ ನಿತ್ಯಾನುಷ್ಠಾನೇ ಬುದ್ಧಿರುತ್ಪದ್ಯತೆ. ಇದಮೇವ ಮಯಾ ಪೂರ್ವಮುಕ್ತಂ. ಏತತ್ ಪ್ರಾಯಃ ಅನ್ಯತ್ರ ನ ದೃಶ್ಯತೆ ಅಯಂ ವಿಷಯಃ. ಪ್ರಾಯಃ ಅನ್ಯತ್ರ ಕಾಮ್ಯಾನಾಂ ಕರ್ಮಣಾಂ ಕಾಮ್ಯಮೇವ ಫಲಂ ಭವತಿ ಸ್ವರ್ಗಾದಿಕಂ ಇತಿ ಅನ್ಯತ್ರ ದೃಶ್ಯತೆ ಪ್ರಾಯಃ. ಕಿಂತು ಅತ್ರ ಸ್ಪಷ್ಟಂ ಏವಮುಚ್ಯತೆ ಕಾಮ್ಯೇ ಪುಣ್ಯೇ ಆನುಷಂಗಿಕೀ ಶುದ್ಧಿಃ ಅಸ್ತಿ ಇತಿ. ಅಯಂ ಅಪೂರ್ವೋ ವಿಷಯಃ. ಅನ್ಯತ್ರ ಪ್ರಾಯಃ ನ ದೃಶ್ಯತೆ. ಕಾಮ್ಯೇ ಪುಣ್ಯೇ ಅಪಿ ಆನುಷಂಗಿಕೀ ಶುದ್ಧಿಃ ಅಸ್ತಿ. ಆನುಷಂಗಿಕಿ ಇತ್ಯುಕ್ತೆ ಶುದ್ಧಿಃ ಕಾಮ್ಯಾನಾಂ ಕರ್ಮಣಾಂ ಮುಖ್ಯಂ ಫಲಂ ನ ಭವತಿ ಕಿಂತು ಗೌಣಂ ಫಲಂ ಭವತಿ ಇತ್ಯಭಿಪ್ರಾಯಃ. ಗೌಣಫಲತ್ವೇನ ಶುದ್ಧಿಫಲಂ ಕಾಮ್ಯಾನಾಂ ಕರ್ಮಣಾಂ ಅಪಿ ಅಸ್ತಿ. ಯದ್ಯಪಿ ಅತ್ಯಂತಂ ಶುದ್ಧಂ ನ ಭವೇತ್ ಕಾಮ್ಯಕರ್ಮಾನುಷ್ಠಾನೇನ
तथापि किञ्चित् शुद्धं भवति। ततो नित्यानुष्ठाने बुद्धिरुत्पद्यते। काम्यकर्मानुष्ठानद्वारा यदा चित्तं किञ्चित् शुद्धं भवति तदा ततः तया शुद्ध्या काम्यकर्मानुष्ठानेन प्राप्तया शुद्ध्या नित्यानुष्ठाने बुद्धिः उत्पद्यते। अन्यथा नित्यानुष्ठाने कस्यचित् बुद्धिरेव नोदीयात्। यदि सः उच्यते त्वया नित्यं कर्म अनुष्ठेयं, सन्ध्यावन्दनादिकम् अनुष्ठेयम् इत्युच्यते चेत् सः पृच्छेत् किमर्थं, कुतः अनुष्ठेयं, किं प्रयोजनम् इत्येव पृच्छेत्। तस्मादेव आधुनिकाः बहवः नित्यानि कर्म परित्यजन्ति। चित्तशुद्धेः पूर्वमेव कर्मत्यागिनो भवन्ति। ततः नित्यानुष्ठाने बुद्धिरुत्पद्यते। एवं नित्येहया, नित्येहया इत्युक्ते नित्यकर्मानुष्ठानेन विशुद्धबुद्धेः, क्षालितधियः इत्यस्ति मूले, तस्य अर्थः विशुद्धबुद्धेः काम्यकर्मफलेषु वैराग्यं जायते इत्यर्थः। काम्यकर्मफलेषु तेषां वैराग्यं जायते। पूर्वं किञ्चित् वैराग्यं जातं, नित्यकर्मानुष्ठानेन तद्वैराग्यं प्रबलं भवति, वृद्धं भवति। अग्रिमस्य श्लोकस्य सम्बन्धः कीदृग्वैराग्यम् उत्पद्यते इति उच्यते। कीदृग्वैराग्यमुत्पद्यते, तस्य वैराग्यं कीदृशं भवति इत्येतत् उच्यते। नरकाद्भिर्यथा स्याभूत् तथा काम्यफलादपि यथार्थदर्शनात् तस्मात् नित्यं कर्म चिकीर्षति। इदानीं यः काम्यकर्मानुष्ठानद्वारा येन किञ्चित् ईषत् चित्तशुद्धिः प्राप्ता, तस्य चित्तशुद्धिः कीदृशी भवति इत्येतदुच्यते। इत्युक्ते तस्य वैराग्यं कीदृशं भवति इत्येतत् प्रदर्श्यते। नरकाद्भिः यथा स्यासीत्, पूर्वं वैराग्योत्पत्तेः पूर्वमेव अस्य नरकात् भीतिः आसीत्। नरकात् भयम् आसीत्। अस्य नरकं न जिगमिषति, कुतः तत्र क्लेशो वर्तते, दुःखं वर्तते इत्येतत् जानाति। तस्मादेव नरकात् प्रायः सर्वोऽपि जनः बिभेति। यः आस्तिको वर्तते, नास्तिकानां तु भयं नास्ति, किन्तु ये आस्तिकाः सन्ति प्रायः सर्वेपि आस्तिकाः नरकात् बिभ्यति। अस्यापि कस्यचित् मुमुक्षोः यथा पूर्वमित्युक्ते चित्तशुद्धेः पूर्वं, वैराग्योत्पत्तेः पूर्वम् अस्य यथा
नरकात् भीतिः आसीत् भीः इत्युक्ते भीतिः भयं यथा आसीत् यथा अभूत् अस्य अभूत् तथा इदानीं वैराग्योत्पत्त्यनन्तरं चित्तशुद्ध्युत्पत्त्यनन्तरं यथार्थदर्शनात् यदा अयं नित्यकर्मानुष्ठानेन यथार्थं पश्यति इत्युक्ते काम्येषु विषयेषु दोषं पश्यति तदा यथार्थदर्शनात् इत्युक्ते विषयाणां याथार्थ्यं यदा पश्यति सर्वेपि विषयाः क्षणिकाः एतेभ्यः विषयेभ्यः मया शाश्वतं सुखं न प्राप्यते यद्यपि सुखं प्राप्यते तदपि क्षणिकम् अपि च सुखादपि आधिक्येन तत्र दुःखमेव वर्तते सुखापेक्षया अपि दुःखमेव अधिकं वर्तते इति विषयाणां भौतिकानां लौकिकानां विषयाणां याथार्थ्यम् अयं पश्यति तदा काम्यफलादपि वैराग्यम् उदेति यथा नरकात् भीतिरासीत् तथैव काम्यफलादपि अस्य भीतिर्भवति काम्यफलादपि भीतिः भवति इत्यन्वयः स्यात् तत्र अन्वयः यथा अस्य नरकात् भीः अभूत् तथा यथार्थदर्शनात् काम्यफलादपि वैराग्यम् उपजायते विरामः वैराग्यम् उपजायते इति अध्याहारः यथा नरकात् अस्माकं वैराग्यं वर्तते नरके अस्माकं वैराग्यं वर्तते काम्यकर्मफलादपि भीः उपजायते इत्यपि वक्तुं शक्यते काम्यकर्मफलादिति पञ्चमी वर्तते तस्मात् काम्यफलादपि भीः उपजायते अत्र भीः इत्यनेन वैराग्यं विवक्षितम् यथा नरके अस्माकं वैराग्यं वर्तते नरकं प्राप्तुं नेच्छामः तस्य परिहारमेव इच्छामः तथैव अयं विरक्तः काम्यफले अपि विरक्तो भवति काम्यकर्मफलं नेच्छति किन्तु तस्य फलस्य परिहारमेव इच्छति नाहं काम्यफलमिच्छामि नाहं स्वर्गं गन्तुमिच्छामि इत्येव अस्य चिन्ता भवति व्याख्यानं तस्मात् नित्यं कर्म चिकीर्षति तत्र अन्वयः तस्मात् नित्यं कर्म चिकीर्षति इत्यन्वयः व्याख्यानं यथार्थदर्शनादिति यथार्थदर्शनात् इत्युक्ते काम्यफलस्य अनित्यत्व सातिशयत्व दुःखबहुलत्वादि दोषदर्शनात् यदा काम्यफलस्य एतान् दोषान् सः पश्यति सः जानाति कीदृशाः दोषाः सन्ति काम्यफले इत्युक्ते अनित्यत्वं
इति एकः दोषः, सातिशयत्वम् इति अपरः। सातिशयत्वम् इत्युक्ते यत् अस्माभिः किञ्चित् फलं प्राप्तं चेत् तस्मादपि अधिकं फलं प्राप्तुं शक्यते, एतन्न पर्याप्तम्, अन्येन केनचित् इतोपि अधिकं प्राप्तम् इत्यस्माकं चिन्ता भवेत् खलु। तस्मात् काम्यस्य कर्मणः फलं सातिशयं भवति, इतोप्यधिकं किञ्चित् भवितुमर्हति इति। सातिशयत्वं, दुःखबहुलत्वम् अपि च काम्ये फले दुःखं वर्तते। आर्जने दुःखं, रक्षणे दुःखं, व्यये दुःखम्, एवं तस्मिन् फले दुःखबहुलत्वं वर्तते इत्यादयः बहवः दोषाः काम्येषु विषयेषु वर्तन्ते। एतेषां दोषाणां दर्शनात् काम्यकर्मभ्यः व्यावृत्तः अयं काम्यकर्मभ्यः व्यावृत्तो भवति। इत्युक्ते काम्यानि कर्माणि अयं त्यजति। आदौ काम्यानि एव कर्माणि अनुतिष्ठति, ततः परं काम्यैः कर्मभिः सह एव नित्यानि अपि कर्माणि अनुतिष्ठति। इत्युक्ते उभे अपि कर्मणि अनुतिष्ठति, काम्यं च निष्कामं च। ततः परं तदा यदा काम्यं कर्म तेन सह निष्कामम् अपि अनुतिष्ठति, तदा किं भवति, अस्य ईदृशं वैराग्यमुदेति। कञ्चित् कालानन्तरम् अस्य एवं भवति। कालक्रमेण इदानीं मम किमपि काम्यं फलं मया नेष्यते, तस्मात् काम्यं कर्मं सर्वं त्यक्त्वा नित्यादीन्येव कर्माणि अनुतिष्ठामि इति सः चिन्तयति। तदेवात्र उच्यते नित्यम् एव कर्म चिकीर्षति। अस्यामवस्थायां सः काम्यं कर्म संपूर्णं परित्यज्य निष्काममेव कर्म, नित्यम् एव कर्म, नित्यम् इत्युक्ते निष्कामम् इत्यभिप्रायः, निष्कामम् एव कर्म अनुतिष्ठति, चिकीर्षति इत्युक्ते कर्तुम् इच्छति। अग्रिमस्य श्लोकस्य सम्बन्धः एवं नित्यनैमित्तिककर्मानुष्ठानेन शुध्यमानन्तु तच्चित्तम् ईश्वरार्पितकर्मभिः वैराग्यं ब्रह्मलोकादौ व्यनक्त्यथ सुनिर्मलम्। इदानीं सः नित्यनैमित्तिकादिकम् एव कर्म अनुतिष्ठति। अस्यामवस्थायां काम्यं कर्म सर्वं त्यक्त्वा नित्यादीनि एव कर्माणि अनुतिष्ठति। तेन किं भवति इति चेत् एवं नित्यनैमित्तिककर्मानुष्ठानेन शुध्यमानं तु तच्चित्तं, अत्र अन्वयः, अथ ततः परम् इत्युक्ते, अथ इत्युक्ते नित्यादीनाम् अनुष्ठानेन क्रमेण ईश्वरार्पितकर्मभिः इत्युक्ते निष्कामं कर्म
कथम् अनुष्ठीयते इत्येतदुच्यते। कीदृश्या भावनया निष्कामं कर्म अनुष्ठेयम् इत्येतत् अभिप्रेत्य ईश्वरार्पितकर्मभिः इत्युच्यते। ईश्वरार्पणबुद्ध्या सर्वेषां विहितानां कर्मणाम् अनुष्ठानं न तु फलापेक्षया। शुध्यमानं सुनिर्मलं तच्चित्तं, तस्य चित्तं शुध्यमानं भवति, शनैः शनैः शुद्धं भवति, अन्ततो गत्वा सुनिर्मलं भवति, अत्यन्तं शुद्धं भवति। तदा ब्रह्मलोकादौ वैराग्यं व्यनक्ति। तस्मिन् चित्ते तस्य चित्ते ब्रह्मलोकादौ अपि वैराग्यम् उदेति। वैराग्यं व्यनक्ति, चित्तं वैराग्यं व्यनक्ति। व्यनक्ति इत्युक्ते प्रदर्शयति, प्रकटयति। व्याख्यानं भवत्वेवं काम्यपरित्यागेन नित्यनैमित्तिककर्मणाम् एव अनुष्ठानं, तथापि केन द्वारेण तेषां मोक्षहेतुत्वम् इत्यत आह। भवतु एवं काम्यपरित्यागेन सः काम्यं कर्म त्यक्त्वा नित्यनैमित्तिककर्मणाम् एव अनुष्ठानं करोति इत्येतदुक्तमासीत्। तथापि केन द्वारेण तेषां मोक्षहेतुत्वम् इत्युक्ते केवलनिष्कामकर्मानुष्ठानस्य मोक्षहेतुत्वं कथं भवति इति चेत् तदुच्यते। अत आह एवम् इति। चित्तशुद्धि वैराग्यातिशयोत्पादनद्वारेण इत्यर्थः। यदा केवलं नित्यं कर्म, नित्यनैमित्तिकादिकं कर्म अनुतिष्ठति, इत्युक्ते केवलं निष्कामं कर्म अनुतिष्ठति, तदा वैराग्यातिशयः अस्य उदेति। पूर्वमेव किञ्चित् वैराग्यमासीत्। यदा काम्येन कर्मणा सह एव नित्यं कर्म अनुष्ठितवान्, तदा एव अनेन किञ्चित् वैराग्यं प्राप्तम्। इत्युक्ते अस्मिन् लोके ये विषयाः सन्ति तेषु अनेन वैराग्यं प्राप्तम्। अपि च स्वर्गादिषु केषुचित् लोकेषु अपि तेन वैराग्यं प्राप्तम्। किन्तु तस्मादपि अधिकं यत् स्थानं भवति, उत्कृष्टं यत् स्थानं भवति ब्रह्मलोकादिकं, तत्र अस्य वैराग्यं प्रायः नोत्पन्नमासीत्। किन्तु यदा केवलं नित्यनैमित्तिकं कर्म अनुतिष्ठति ईश्वरार्पणबुद्ध्या, तदा ब्रह्मलोकपर्यन्तम् अस्मिन् संसारे यत्किञ्चित् वर्तते, यत्किञ्चित् प्राप्तव्यं वर्तते, तत्र सर्वत्रापि अस्य वैराग्यमुदेति। इत्युक्ते वैराग्यस्य तीव्रता वर्धते इत्यभिप्रायः। पूर्वम् उत्कृष्टेषु स्थानेषु अस्य वैराग्यं नासीत्, निकृष्टेषु स्थानेषु वैराग्यमासीत्। इत्युक्ते अस्मिन् लोके ये भोगाः सन्ति, यानि सुखानि सन्ति, तेषु वैराग्यं पूर्वमेव उत्पन्नम्। इदानीं किं जातम् इति चेत् ये परलोकभोगाः सन्ति, तत्रापि ब्रह्मलोकपर्यन्तं ये परलोकभोगाः सन्ति, तत्रापि अस्य वैराग्यम् उत्पन्नम् इति। वैराग्यं तीव्रतरं भवति तस्य।
ತದೇವೋಕ್ತಂ ವೈರಾಗ್ಯ ಅತಿಶಯೋತ್ಪಾದನದ್ವಾರೇಣ ನಿತ್ಯನೈಮಿತ್ತಿಕಾದಿಕಂ ಕರ್ಮ ವೈರಾಗ್ಯಾತಿಶಯೋತ್ಪಾದನದ್ವಾರೇಣ ಇತ್ಯುಕ್ತೆ ತೀವ್ರವೈರಾಗ್ಯೋತ್ಪಾದನದ್ವಾರೇಣ ಪರಂಪರೆಯ ಮೋಕ್ಷಸಾಧನತ್ವಂ ಪ್ರಾಪ್ನುವಂತಿ ಇತ್ಯಭಿಪ್ರಾಯ. ಅಗ್ರಿಮಸ್ಯ ಶ್ಲೋಕಸ್ಯ ಸಂಬಂಧಃ ಯಸ್ಮಾತ್ ರಜಸ್ತಮೋಮಲೋಪಸಂಸೃಷ್ಟಂ ಏವ ಚಿತ್ತಂ ಕಾಮಬಡಿಶೇನ ಆಕೃಷ್ಯ ವಿಷಯದುರಂತಸೂನಾಸ್ಥಾನೇಷು ನಿಕ್ಷಿಪ್ಯತೆ. ತಸ್ಮಾತ್ ಕರ್ಮಾನುಷ್ಠಾನ ಪರಿಮಾರ್ಜನೇನ ಅಪವಿದ್ಧರಜಸ್ತಮೋಮಲಂ ಪ್ರಸನ್ನಂ ಅನಾಕುಲಂ ಸಮ್ಮಾರ್ಜಿತಸ್ಫಟಿಕಶಿಲಾಕಲ್ಪಂ ಬಾಹ್ಯವಿಷಯಹೇತುಕೇನ ಚ ರಾಗದ್ವೇಷಾತ್ಮಕೇನ ಅತಿಗ್ರಹಬಡಿಶೇನ ಅನಾಕೃಷ್ಯಮಾಣಂ ವಿಧೂತಾಶೇಷಕಲ್ಮಷಂ ಪ್ರತ್ಯಂಮಾತ್ರಪ್ರವಣಂ ಚಿತ್ತದರ್ಪಣಂ ಅವತಿಷ್ಠತೆ ಅತ ಇದಂ ಅಭಿಧೀಯತೆ. ತಸ್ಯ ಚಿತ್ತಶುದ್ಧಿಃ ಕಥಂ ಉದೇತಿ ಇತ್ಯೇತದ್ ವ್ಯಾಖ್ಯಾಯತೆ. ಯಸ್ಮಾದ್ಧೇತೋಃ ರಜಸ್ತಮೋಮಲೋಪಸೃಷ್ಟಂ ಏವ ಚಿತ್ತಂ ಯತ್ ಚಿತ್ತಂ ಮಲಿನಂ ಭವತಿ. ಕಥಂ ಮಲಿನಂ ಭವತಿ ಇತಿ ಚೇತ್ ರಜಸ್ತಮೋಮಲೋಪಸಂಸೃಷ್ಟಂ ಭವತಿ. ತತ್ರ ರಜೋಗುಣಸ್ಯ ತಮೋಗುಣಸ್ಯ ಚ ಯದಾ ಆಧಿಕ್ಯಂ ಭವತಿ ತದಾ ತತ್ ಮಲಿನಂ ಚಿತ್ತಂ ಭವತಿ. ತಾದೃಶಂ ಚಿತ್ತಂ ಕಾಮಬಡಿಶೇನ ಆಕೃಷ್ಯ ಕಾಮಬಡಿಶಂ ಕಾಮಃ ಏವ ಬಡಿಶಂ ಬಡಿಶಂ ಇತ್ಯುಕ್ತೆ ಮತ್ಸ್ಯವೇಧನಂ ಬೈಟ್ ಇತಿ ಕಥ್ಯತೆ ಖಲು ಆಂಗ್ಲಭಾಷೆಯ ಬೈಟ್ ತದೇವ ಬಡಿಶಂ ಇತ್ಯುಚ್ಯತೆ. ಅತ್ರ ಚಿತ್ತಂ ಮತ್ಸ್ಯವದ್ ಭವತಿ. ಚಿತ್ತಂ ಮತ್ಸ್ಯಸ್ಥಾನೀಯಂ ಭವತಿ. ತತ್ ಮತ್ಸ್ಯಸ್ಥಾನೀಯಂ ಚಿತ್ತಂ ಕಾಮರೂಪೇಣ ಬಡಿಶೇನ ಆಕೃಷ್ಯತೆ. ಯಥಾ ಮತ್ಸ್ಯಂ ಬಡಿಶೇನ ಆಕೃಷ್ಟಂ ಭವತಿ ತಥೈವ ಮತ್ಸ್ಯಃ ಬಡಿಶೇನ ಆಕೃಷ್ಟೋ ಭವತಿ ತಥೈವ ಇದಂ ಚಿತ್ತರೂಪಂ ಮತ್ಸ್ಯಂ ಚಿತ್ತರೂಪಃ ಮತ್ಸ್ಯಃ ಅಯಂ ಕಾಮಬಡಿಶೇನ ಆಕೃಷ್ಟೋ ಭವತಿ. ಆಕೃಷ್ಯ ವಿಷಯದುರಂತಸೂನಾಸ್ಥಾನೇಷು ನಿಕ್ಷಿಪ್ಯತೆ. ಚಿತ್ತಂ ಯದಾ ಬಡಿಶೇನ ಕಿಂಚಿತ್ ಆಕೃಷ್ಟಂ ಭವತಿ, ಕಶ್ಚಿತ್ ಮತ್ಸ್ಯಃ ಆಕೃಷ್ಟೋ ಭವತಿ, ಸಹ ಮತ್ಸ್ಯಃ ತಸ್ಯ ಕಿಂ ಭವತಿ ಅಂತೆ ತತ್ರ ಬಡಿಶೇ ಯತ್ ಹಿಂಸಾಸ್ಥಾನಂ ಭವತಿ. ತತ್ರ ಶಿತಂ ಕಿಂಚಿತ್ ವರ್ತತೆ ಖಲು, ಸೂಚೀಸದೃಶಂ ಕಿಂಚಿತ್ ವರ್ತತೆ, ತದೇವ ಹಿಂಸಾಸ್ಥಾನಮಿತ್ಯುಚ್ಯತೆ. ತಥೈವ ಇದಂ ಚಿತ್ತಂ ಅಪಿ ವಿಷಯರೂಪೇ ಹಿಂಸಾಸ್ಥಾನೆ ನಿಕ್ಷಿಪ್ಯತೆ. ವಿಷಯದುರಂತಸೂನಾಸ್ಥಾನೇಷು, ಸೂನಾಸ್ಥಾನಂ ಇತ್ಯುಕ್ತೆ ಹಿಂಸಾಸ್ಥಾನಂ ಇತ್ಯರ್ಥಃ. ಹಿಂಸಾಜನಕಂ ಕಿಂಚಿತ್ ತತ್ ಕಿಂ ಇತ್ಯುಕ್ತೆ ವಿಷಯಃ.
दुरन्तसूनास्थानम् इदं सूनास्थानं दुरन्तं भवति दुःखेन अन्तः यस्य तद् दुरन्तम् अस्य अन्तं दुःखेन एव भवति इत्युक्ते दुःखे एव अस्य अन्तो भवति यदा विषयः अस्माभिः प्राप्यते भुज्यते सः भोगः दुःखे एव पर्यवस्यति तस्मादेव दुरन्तसूनास्थानम् इत्युक्तम् विषयदुरन्तसूनास्थानेषु दुरन्तानि च ते सूनास्थानानि दुरन्तसूनास्थानानि विषयाः एव दुरन्तसूनास्थानानि विषयदुरन्तसूनास्थानानि तेषु विषयदुरन्तसूनास्थानेषु इति समासः तत्र निक्षिप्यते किं निक्षिप्यते चित्तं निक्षिप्यते कामबडिशेन इदं चित्तम् आकृष्य विषयेषु हिंसास्थानेषु विषयरूपेषु हिंसास्थानेषु निक्षिप्यते तस्मात् नित्यनैमित्तिककर्मानुष्ठानपरिमार्जनेन यस्मात् एवं यदा कामो वर्तते तदा चित्तम् आकृष्यते आकृष्य हिंसां आकृष्टं भूत्वा चित्तं हिंसां प्राप्नोति तस्मात् तस्य हिंसायाः परिहारार्थं किं करणीयं चित्तस्य रक्षणं कथं करणीयम् इति चेत् नित्यनैमित्तिककर्मानुष्ठानपरिमार्जनेन नित्यनैमित्तिककर्मानुष्ठानेन चित्तस्य परिमार्जनं करणीयम् इत्युक्ते तत्र ये रजस्तमो मलाः सन्ति रजस्तमो मलानि यानि सन्ति तेषां परिमार्जनं करणीयं शोधनं करणीयम् परिमार्जनेन अपविद्धरजस्तमोमलं यदा तस्य रजः तमः रजस्तमो रूपं यद् मलं वर्तते तद्यदा अपविद्धं भवति अपगतं भवति नष्टं भवति तदा चित्तं प्रसन्नं भवति प्रसन्नम् अनाकुलम् अनाकुलम् इत्युक्ते निश्चलं भवति स्थिरीभवति अन्यथा चित्तं स्थैर्यं न प्राप्नोति इतस्ततो धावति किन्तु इदानीं चित्तं प्रसन्नं भवति अपि च अनाकुलं निश्चलं भवति तत्र दृष्टान्तः प्रदर्श्यते सम्मार्जितस्फटिकशिलाकल्पम् सम्मार्जितं यत् स्फटिकं वर्तते शुद्धीकृतं यत् स्फटिकं वर्तते स्फटिकशिला वर्तते तत्सदृशम् इदं चित्तं भवति यथा शुद्धीकृता काचित् स्फटिकशिला स्पष्टा भवति तत्र स्पष्टं सर्वं दृश्यते तथैव इदमपि चित्तं शुद्धं भवति यदा चित्तं शुद्धं भवति तदा सर्वं स्पष्टतया अवगन्तुं पारयति तत्र विवेकः उदेति चित्तं विवेकसमर्थं भवति बाह्यविषयहेतुकेन च रागद्वेषात्मकेन अतिग्रहबडिशेन अनाकृष्यमाणं तदा इदं चित्तं रागद्वेषात्मकेन बडिशेन पूर्वं कामः बडिशम् इत्युक्तमासीत्
अत्र रागद्वेषात्मकं बडिशम् इत्युक्तं। रागः इत्युक्ते कामः एव, द्वेषः अपि तस्यैव कार्यं भवति। कामात् क्रोधोऽभिजायते इत्युक्तं खलु। क्रोधः इत्युक्ते द्वेषः। तस्मात् रागद्वेषरूपं बडिशम्। तत् बडिशम् एव अतिग्रहः इत्युक्तं वर्तते। तत्र श्रुतौ क्वचित् अष्टौ ग्रहाः अष्टौ अतिग्रहाः तत्र टिप्पणी द्रष्टव्या। 57तमे पृष्ठे प्रथमा टिप्पणी द्रष्टव्या। अष्टौ ग्रहाः अष्टौ अतिग्रहाः इत्यत्र श्रुतौ ग्राहकत्वात् ग्रहत्वम् इन्द्रियाणां, तत्र इन्द्रियाणि ग्रहाः इत्युच्यन्ते। कुतः? ग्राहकत्वात् इन्द्रियाणि ग्रहाः भवन्ति। अतीव बन्धकत्वात् कामस्य अतिग्रहत्वम्। इन्द्रियाणि ग्रहाः इत्युक्तानि, कामः अतिग्रहो भवति। अतिग्रहः इत्युक्ते अत्यन्तं बन्धकत्वात्, अत्यन्तं बन्धनकारणं भवति कामः। तस्मात् अतिग्रहः कामः। तदेव उक्तं रागद्वेषात्मकेन अतिग्रहबडिशेन। बाह्यविषयहेतुकेन अयं कामः अथवा रागद्वेषः, रागद्वेषरूपं यद् बडिशं वर्तते तस्य हेतुः किम् इत्युक्ते बाह्यविषयः एव तस्य हेतुर्भवति। यदा बाह्यः कश्चिद् विषयः अस्माभिर्दृश्यते तदैव कामः उत्पद्यते। तस्मात् अस्य बडिशस्य हेतुर्भवति कामः। कामः बडिशं, तस्य हेतुः बाह्यविषयाः। आकृष्यमाणं इदानीम् अनाकृष्यमाणं, पूर्वम् आकृष्यमाणमासीत्, इदानीम् अनाकृष्यमाणं। यदा चित्तशुद्धिः सम्पादिता तदा इदं चित्तम् अनाकृष्यमाणं भवति। विधूताशेषकल्मषं। कुतः अनाकृष्यमाणम् इत्युक्ते विधूताशेषकल्मषम्। अस्मात् चित्तात् कल्मषं सम्पूर्णतः अशेषतः नष्टं भवति। शुद्धम् इदं चित्तम् इदानीं प्रत्यङ्मात्रप्रवणं चित्तदर्पणम् अवतिष्ठते। चित्तदर्पणम् इदं चित्तं दर्पणम् इत्युच्यते। इत्युक्ते दर्पणवत् स्पष्टतया अस्मिन् चित्ते वस्तुनः याथात्म्यं ज्ञातुं शक्यते। यथा कस्मिंश्चित् स्पष्टे दर्पणे अस्माकं मुखस्य प्रतिबिम्बं स्पष्टतया द्रष्टुं शक्यते, तथैव शुद्धे चित्ते वस्तुनः, कस्यचित् वस्तुनः विषयस्य याथात्म्यं स्पष्टम् अवगन्तुं शक्यते। इत्युक्ते चित्तं विवेकसमर्थं भवति। तस्मादेव चित्तदर्पणम् इत्युक्तम्। प्रत्यङ्मात्रप्रवणम् अवतिष्ठते। तदा बाह्येभ्यः विषयेभ्यः व्यावृत्य इदं चित्तं प्रत्यङ्मात्रप्रवणं भवति। प्रत्यङ्मात्रप्रवणम् इत्युक्ते प्रत्यगात्मनि एव रतं भवति इदं चित्तं। मया
ಬಾಹ್ಯಃ ವಿಷಯಃ ನ ಪ್ರಾಪ್ತವ್ಯಃ ಪ್ರತ್ಯಗಾತ್ಮ ಏವ ಪ್ರಾಪ್ತವ್ಯಃ ಪ್ರತ್ಯಗಾತ್ಮ ಏವ ಜ್ಞಾತವ್ಯಃ ಇತಿ ಪ್ರತ್ಯಗಾತ್ಮ ವಿವಿದಿಷಾ ತಸ್ಯ ತೀವ್ರಾ ಭವತಿ. ತದೇವೋಕ್ತಂ ಪ್ರತ್ಯಂಮಾತ್ರ ಪ್ರವಣಂ ಅವತಿಷ್ಠತೆ ಇತಿ. ಅತಃ ಇದಂ ಅಭಿಧೀಯತೆ. ವ್ಯುತ್ಥಿತಾಶೇಷಕಾಮೇಭ್ಯೋ ಯದಾಧೀರವತಿಷ್ಠತೆ ತದೈವ ಪ್ರತ್ಯಗಾತ್ಮಾನಂ ಸ್ವಯಮೇವಾವಿವಿಕ್ಷತಿ. ಯದಾ ಅಸ್ಯ ಅನ್ವಯಃ ಯದಾ ಧೀಃ ಅಶೇಷಕಾಮೇಭ್ಯಃ ವ್ಯುತ್ಥಿತಾ ಸತಿ ಅವತಿಷ್ಠತೆ ತದಾ ಏವ ಸ್ವಯಂ ಏವ ಪ್ರತ್ಯಗಾತ್ಮಾನಂ ಆವಿವಿಕ್ಷತಿ. ಯದಾ ಧೀಃ ಶುದ್ಧಾ ಧೀಃ ಅಶೇಷಕಾಮೇಭ್ಯಃ ವ್ಯುತ್ಥಿತಾ ಸತಿ. ಅಶೇಷಕಾಮೇಭ್ಯಃ ವ್ಯುತ್ಥಿತಾ ಇತ್ಯುಕ್ತೆ ವಿಮುಖಾ ಸತಿ, ವಿರಕ್ತಾ ಸತಿ. ಅವತಿಷ್ಠತೆ. ಅವತಿಷ್ಠತೆ ಇತ್ಯುಕ್ತೆ ಸ್ಥಿರೀಭವತಿ, ನಿಶ್ಚಲೀಭವತಿ, ಪ್ರಸನ್ನಾ ಭವತಿ. ತದಾ ಏವ ಸ್ವಯಂ ಏವ ಸ್ವಯಂ ಪ್ರತ್ಯಗಾತ್ಮಾನಂ ಇತ್ಯುಕ್ತೆ ಆತ್ಮನಃ ಸ್ವರೂಪಂ ಆವಿವಿಕ್ಷತಿ. ಆವಿವಿಕ್ಷತಿ ಇತ್ಯುಕ್ತೆ ಪ್ರವೇಷ್ಟುಂ ಇಚ್ಛತಿ, ಆಭಿಮುಖ್ಯೇನ ಪ್ರವೇಷ್ಟುಂ ಇಚ್ಛತಿ ಇತ್ಯರ್ಥಃ. ಆವಿವಿಕ್ಷತಿ ಪ್ರತ್ಯಗಾತ್ಮಾನಂ ಸ್ವಯಂ ಏವ ಆವಿವಿಕ್ಷತಿ ಇತ್ಯುಕ್ತೆ ಪ್ರತ್ಯಗ್ಪ್ರವಣತಾಂ ಪ್ರಾಪ್ನೋತಿ. ಪ್ರತ್ಯಗಾತ್ಮನಿ ಏವ ಜಿಜ್ಞಾಸಾಂ ಪ್ರಾಪ್ನೋತಿ. ಮಯಾ ಪ್ರತ್ಯಗಾತ್ಮ ಏವ ಜ್ಞಾತವ್ಯಃ ಪ್ರತ್ಯಗಾತ್ಮ ಏವ ಪ್ರಾಪ್ತವ್ಯಃ ಇತಿ ಈದೃಶಿ ಇಚ್ಛಾ ತಸ್ಯ ಉದೇತಿ. ಇದಾನೀಂ ಸ್ಥಾಪಯಾಮಃ. ಓಂ ಪೂರ್ಣಮದಃ ಪೂರ್ಣಮಿದಂ ಪೂರ್ಣಾತ್ ಪೂರ್ಣಮುದಚ್ಯತೆ ಪೂರ್ಣಸ್ಯ ಪೂರ್ಣಮಾದಾಯ ಪೂರ್ಣಮೇವಾವಶಿಷ್ಯತೆ. ಓಂ ಶಾಂತಿಃ ಶಾಂತಿಃ ಶಾಂತಿಃ. ಹರಿಃ ಓಂ.